कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ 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 कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः
कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ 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 कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ
कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्।
कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे
कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्। कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात्।
छायापुत्राय धीमहि तन्नः शनि प्रचोदयात् कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात् ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनि प्रचोदयात् कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात् ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनि प्रचोदयात् ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनिः प्रचोदयात् ॐ कालात्मजाय विद्महे छायापुत्राय धीमहि तन्नः शनि प्रचोदयात्